व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। भवन्तः यथा जानन्ति साम्प्रतं तृतीयाध्यायस्य चतुर्थपादस्य महाभाष्यस्य विचारः प्रचलति। तत्रादौ अद्य वर्षप्रमाण उलोपश्चान्यतरस्याम् इति सूत्रविषये विचारः प्रवर्तते। पूर्वं काशिकादृष्ट्या अनन्तरं महाभाष्यदृष्ट्या। अत्र काशिकाकारः एतस्य सूत्रस्य व्याख्यानं कुर्वन् कथयति कर्मणि इत्येव, अर्थात् एतस्मात् सूत्रात् प्राक् कर्मणि दृश्यविदोः साकल्ये इति सूत्रं वर्तते। कर्मणि दृश्यविदोः साकल्ये इत्यस्मात् सूत्रात् अत्रापि कर्मणि इति अंशस्य अत्र अनुवृत्तिर्भवति। तेन पूरयतेः धातोः णमुल् प्रत्ययो भवति। उलोपश्च अस्य पूरयतेः अन्यतरस्यां भवति। समुदायेन चेद वर्षस्य प्रमाणम् इयत्ता गम्यते। अत्र पूरयते धातोः णमुल् प्रत्यय भवति। यद्यपि अत्र भावे इत्यस्य अनुवृत्तिर्वर्तते यस्य विषये विचारः अपि सञ्जातः, किन्तु अत्र कर्मणि इत्यस्य अनुवृत्तेः सत्त्वात् पूरयतेः धातोः कर्मणि णमुल् प्रत्ययो भवति। अत्र पूरयते धातोः यः ऊकारः तस्यापि लोपः भवति विकल्पेन अन्यतरस्याम्। कदा समुदायेन चेद वर्षस्य प्रमाणं यत्ता एतावदेव एवं रूपेण तत्र गम्यते। अत्र प्रयोगः वर्तते गोष्पदपूरं वृष्टो देवः। अत्र गोष्पदपूरं गोष्पदं पूर्यते येन असौ गोष्पद पूरम गोष्पद पूरम एवं रूपेण अत्र पूर धातोः अत्र णमुल् प्रत्यये सति गोष्पदं पूर्यते यत् एवं रूपेण कर्मणि चेत् उच्यते तर्हि गोः पदं पूरयन् अत्र एवं रूपेण गोः पदं पूरयन् वृष्टो देवः इति गोष्पद पूरं वृष्टो देव एवं रूपेण अत्र एतस्य विग्रहः कर्मणि एव गोष्पदं पूरयन् वृष्टो देवः एवं रूपेण। तो अत्र गोष्पद पूर्वक अत्र पूरधातोः अत्र किं भवति अणमुल् प्रत्ययः भवति। गोष्पद पूरमिति जायते। एवं सीतापुरं वृष्टो देवः सीताग्रं वृष्टो देवः। अत्रापि तथैव बोध्यम्। अत्रापि पूरधातोः अत्र णमुल् प्रत्यये कृते सति एवं रूपेण भवति एवं रूपं भवति। तत्र सीताप्रं वृष्टो देवः, क्षम्यतां सीताप्रम् अर्थात् पूर इत्यत्र ऊकारस्य यदा लोपः भवति तदा सीताप्रम् इति भवति। एवं अत्र प्रयोगः अत्र कृतः वर्तते।
अत्र यल्लिखितं वर्तते लोपश्च अस्य अन्यतरस्य उ लोपश्च अस्य अन्यतरम् इत्यत्र अस्य इति षष्ठ्यन्त पदस्य ग्रहणस्य किं तात्पर्यम्? अत्र अस्य नाम पूरधातोः एव उपपदस्य न भवेत्। यथा मूषिका बिलपूरं वृष्टो देवः, मूषिका बिलप्रम इति रूपद्वयम् अत्र भवति। अत्र मूषिका इत्यस्य ऊकारस्य लोपः न भवति। मूषिका बिल इत्यस्य मूषिका बिलं पूरयन् वृष्टो देवः इति मूषिका बिल पूरं दृष्टं देव इति भवति। यदा ऊकारस्य लोपः तदा मूषिका विलप्रम इति रूपं जायते। एवं रूपेण अत्र विचारः सञ्जातः। अत्र एतन् विषये अग्रे तत्र भाष्यग्रन्थे किमस्ति तावद्वयं विचारयामः। भाष्यकारः अत्र एतस्मिन् सूत्रे विचारेण कथयति उलोपश्चान्यतरस्यां ग्रहणं शक्यम् अकर्तुम्। अत्र वर्षप्रमाणे इत्येव सूत्रमस्तु। उलोपश्चान्यतरस्याम् एतस्य ग्रहणं न करणीयम्। प्रश्नः भवति यदा उलोपश्चान्यतरस्याम् उलोपश्चास्यान्यतरस्याम् इति ग्रहणं न क्रियते तर्हि गोषपदप्रं वृष्टो देवः इति रूपस्य सिद्धि कथं स्यात्? यदा हि ऊलोपः भवति वैकल्पिकः तदा पकारस्य रेफे संयोगे कृते सति ढमुलि सति गोष्पदप्रं वृष्टो देव इति रूपं संजायते। तर्हि तत् रूपं कथं भवितुमर्हेत् इति प्रश्नः। उच्यते प्रातिः पूरणकर्मा तस्मादेष कः। अत्र गोष्पदं प्राति इति गोष्पदप्रः तम गोष्पदप्रम या गोष्पदं प्राति यत् तद् गोष्पदप्रम। अत्र प्रापूर्णे धातोः गोष्पद पूर्वकार प्रपूर्णे धातुः क इति सूत्रेण क प्रत्यये कृते सति गोष्पदप्रम इति रूपं स्वयमेव स्यात्। अत्र केवलं वर्षप्रमाणे इत्येव सूत्रमस्तु। णमुल् इत्यस्य अनुवृत्तिर्भवेत्। वर्षप्रमाणे णमुल् तत्र धातोः अत्र पूरधातोः अत्र णमुल् प्रत्ययः भवति। अत्र चर्मोदरयोः पूरेः इति सूत्रेण अत्र पूरि धातुः इत्यस्य अत्र अनुवृत्तिः जायते इत्यपि तत्र बोध्यम्। अतएव पूरयते धातोः णमुल् प्रत्ययो भवति। उलोपश्चास्य पूरयते अन्यतरस्यां भवति समुदायेन एवं रूपेण अत्र कल्पितमस्ति। भाष्यकारः एतस्य विषये अग्रे तत्र विचारयति प्रातिः पूरणकर्मा तस्मादेष कः तेन गोष्पदप्रम इति रूपं स्यात्। यदि को विभक्तीनां श्रवणं भवति प्राप्नोति उच्यते यदा क प्रत्ययः स्यात्। यतो हि यदा णमुल् प्रत्ययान्तः गोष्पदप्रम भवति तदा अत्र एतस्य अव्ययसंज्ञा भवति। अव्ययसंज्ञायां सत्याम् अत्र अव्यादासुपा इति सूत्रेण लुकि सति गोष्पदप्रम इत्येव रूपं सर्वासु विभक्तिषु भवति। किन्तु यदा क प्रत्ययः क्रियते तर्हि गोष्पदप्रम गोष्पदप्रे गोष्पदप्राणि एवं रूपाणि एवं भूतानि अपि रूपाणि सर्वासु विभक्तिषु एतस्य स्वरूपं स्यात्। तर्हि कथं तस्य समाधानं कर्तुं शक्यते इति प्रश्नः। यदि को विभक्तीनां श्रवणं स्यात् श्रूयन्ते एव अत्र विभक्तयः तद् यथा एकेन गोषपदप्रेण। भाष्यकारः कथयति एवमस्ति अत्र विभक्तीनां श्रवणं तु जायत एव अन्यथा गोषपदप्रेण इति रूपं कथं स्यात् चेत् अत्र णमुल् प्रत्ययः स्वीक्रियते तर्हि णमुलन्तस्य अव्ययत्वात् गोष्पदप्रेण इति रूपं न सिद्ध्येत्।
एवं रीत्या वर्ष प्रमाण ऊलोपश्चान्यतरस्याम् इत्यत्र ऊलोपश्चान्यतरस्याम् इति ग्रहणस्य प्रत्याख्यानं वार्तिकारेण तद्व्याख्यात्रा भगवता भाष्यकारेण विहितम्। एतस्मिन् विषये अत्र कैयटः किञ्चित् विचारयति। यतोहि कैयटः तत्र किञ्चित् भिन्नमपि विचारति भाष्यदृष्ट्या। किं तत्र प्रयोजनं भवितुमर्हति तस्मिन् विषये कैयटः कथयति। गोष्पदं प्राति इति आतुनुसर्गकी इति को प्रत्ययः क्रियाविशेषणत्वाच्च कर्मत्व नपुंसकत्वे गोष्पदप्रं कल्पम गोष्पदप्रन्तराम इत्यादि प्रयोग सिद्ध्यर्थम उलोपः न विधेयः इति तात्पर्य प्रस्तौति। येषां प्रयोगाणां भाष्यकारेण अनुभ्युपगमात् भाष्य पंक्त्या अनेन ज्ञायते यद् गोष्पद प्रकल्पम गोष्पद प्रन्तरा एवं भूताः प्रयोगाः न कुत्रापि दृश्यन्ते कथम तत्र तेषां तत्र स्वीकारः तथा न वर्तते। अनुभ्युपगमस्तु ओलो प्रत्याख्यानानुन्यथानुपत्या विज्ञायते चेत् एतेषां प्रयोगाणाम् अत्र स्थितिः स्वीक्रियते तर्हि अत्र ऊलोपश्चान्यतरस्याम् इति ग्रहणम् आवश्यकं भवति। तो अत्र भाष्यकारेण यत् तस्य प्रत्याख्यानं कृतं तेन ज्ञायते तत्र अत्र ऊलोपश्चास्यान्यतरस्याम् इति यदा ग्रहणं न क्रियते तदैव एतत् रूपं सिद्धं स्यात्। गोष्पदपूरम् इत्यादेरपि घया सिद्धत्वात् णमुल् कस्मान्न प्रत्याख्यायते। यथा गोष्पदपूरम् इति घय प्रत्यांतमपि स्यात् कर्मणि घय सति सत् नपुंसकमपि स्यात् भवति। तर्हि णमुल् प्रत्ययस्य आवश्यकता नास्ति, संपूर्ण सूत्रमेव प्रत्याख्येयम्। उच्यते स्वरे दोष प्रसंगात्। यतो णमुल् इति लिति स्वरः स्यात् घय प्रत्यय कृति सहि इत्यादि नित्य सूत्रेण आद्युदात् तथा स्यात्। तो स्वरे दोष प्रसंगः अतः अत्र णमुल् क्रियते। तथा हि यदि करणे घयं विधाय षष्ठी तत्पुरुषः क्रियते तदा थाथादि स्वरणे अन्तोदात्तत्वं भवति। भावे तु घञ् बहुव्रीहौ पूर्वपद प्रकृतिस्वरः भवति। णमुल् तु लित् स्वरेण उकारः उदात्तः भवति। गोष्पद प्राप्नोति गोष्पद पूरन्तराम इति च सिद्ध्यति। गोष्पदप्रम इत्यत्र तु नास्ति स्वरभेदः। क प्रत्यय थाथादि स्वरेण अन्तोदात्तः णमुलि ऊलोपे कृते पूर्वस्य उदात्तभाजः अभावात् कृतस्वरेण अन्तदत्वात् अर्थात् क प्रत्यय कृते सति तत्र स्वर दोषः नास्ति। णमुल् प्रत्यय कृते सति यः स्वरः सिद्ध्यति तदे स एव स्वरः अत्र क प्रत्यय कृते अपि अन्तोदात्तरूपः भवितुमर्हेत्। कृतस्वरेण अत्र अन्तोदात्तता स्यात् तस्वर भेदोऽपि नास्ति। अतः एतस्य प्रत्याख्यानं करणीयम् इति भाष्यग्रन्थमेव तत्र कैयटः पोषितवान्। अर्थात् कैयट दृष्ट्यापि एतस्य सूत्रस्य प्रत्याख्यानं भवति। एतत् सूत्रस्थ ऊलोपश्चास्यान्यतरस्याम् इत्यंशस्य प्रत्याख्यानं भवति। अत्र नागेशभट्टः इत्यस्मिन् विषये किमपि अधिकं न वक्ति। केवलं लित् स्वरेण उकारः इति विषये ततः उपपद समासे कृदुत्तर पद प्रकृतिस्वरः कृत्स्वरेण प्रत्ययस्य उदात्तत्वे कृदुत्तर प्रकृतिस्वरेण इत्यर्थः। एवं रूपेण तस्य भाष्य ग्रन्थस्य अथ च कैयट ग्रन्थस्यैव व्याख्यानम् अनेन तथा विहितम्। इत्थम् ऊलोपश्चास्यान्यतरस्याम्
इत्यस्य प्रत्याख्यानं सर्वमतेन सिद्ध्यति। अतः अत्र विचारणीय विषयः वर्तते किम् ऊलोपश्चास्यान्यतरस्याम् इत्यंशः पूर्णरूपेण प्रत्याख्यातो भवति न वा भवति इति विषये किञ्चित् विचारणीयमस्ति। यद्यपि वर्षप्रमाण ऊलोपश्चास्यान्यतरस्याम् इति सूत्रस्य व्याख्यानावसरे भगवता भाष्यकारेण भगवता वररुचिना तद्व्याख्यात्रा कैयटेन तद्व्याख्यात्रा नागेशभट्टेन च कृतं वर्तते। फलतः अत्र ऊलोपश्चास्यान्यतरस्याम् इत्यंशः न करणीयः इति अनेन ज्ञायते। किन्तु वर्षप्रमाण ऊलोपश्चास्यान्यतरस्याम् इत्यंशस्य अस्वीकारे तत्र एतस्य प्राधान्यं तत्र तथा न भवितुम् अर्हति यथा आवश्यकमस्ति। किन्तु एतत्सर्वं विचारयनपि भगवता पाणिनिना सूत्रे अयम् अंशः गृहीतः अनेन ज्ञायते एतस्य किमपि प्रयोजनम् अस्त्येव। किं च तत्प्रयोजनम्? यद्यपि अत्र णमुलि वैकल्पिके ऊकारस्य लोपे सति गोष्पदप्रम् इति रूपं सिद्ध्यति, स्वरे कश्चन भेदः नास्ति, तर्हि एकेनैव यत्नेन प्रयोगद्वयस्य सिद्धेः सत्वात् तत्र तस्मिन्नेव स्थले तस्यैव प्रयोगसिद्धेः प्रत्ययान्तरस्य परिकल्पनमपि गौरवग्रस्तमस्ति इति कृत्वा लोपश्चास्यान्यतरस्याम् इत्यंशस्य स्वीकारेपि दोषः न कल्पनीयः। यद्यपि ऊलोपश्चास्यान्यतरस्याम् इत्यंशस्य पाठे तत्र उच्चारणकृत गौरवमस्ति इति वक्तुं शक्यते, येन एषा या पंक्तिः वर्तते अर्थमात्रा लाघवेन पुत्रोत्समं मन्यन्ते वैयाकरणाः, तदरीत्या अत्र ऊलोपश्चास्यान्यतरस्याम् इत्यंशस्य ग्रहणे गौरवम् उच्चारणकृतं सिद्ध्यति। किन्तु उच्चारणकृत गौरवापेक्षया तत्र विचारपरकमपि गौरवं तत्र सोढव्यं नास्ति इति वक्तुं शक्यते। अतः एकेनैव यत्नेन प्रयोगद्यस्य सिद्धये अथ च ज्ञानकृत गौरवस्य अत्र अस्वीकारे तथाभूतं लाघवम् अस्ति उच्चारणकृत गौरवे सत्यपि अत्र फलमुख गौरवस्य अदोषत्वात् इति रीत्या वर्षप्रमाण ऊलोपश्चास्यान्यतरस्याम् सूत्रे ऊलोपश्चास्यान्यतरस्याम् इत्यंशस्य ग्रहणेऽपि न कश्चन दोषः इति धियैव भगवता पाणिनिना सूत्रे अयम् अंशः गृहीतः इति वक्तुं शक्यते। अग्रे सूत्रमस्ति कर्णे हनः। कर्णे हनः इति सूत्रं यदस्ति तत्सूत्रम् अत्र किं करोति, कश्चार्थः एतस्य सूत्रस्य इति विषये काशिकाकारः कथयति। कर्णे उपपदे हन् धातोः णमुल प्रत्ययो भवति। कर्णे उपपदे, कर्णे तत्र उपपदे सति, कर्णे उपपदे इत्यस्य एवं नास्ति कर्ण शब्दे उपपदे, अपितु कर्ण संज्ञके पदे उपपदे सति हन धातोः णमुल प्रत्ययः भवति। पाणिघातं वेदिं हन्ति एवं अत्र रूपं वर्तते। अत्र पाणिभ्यां हन्ति
या पाणिना हन्ति एवं रीत्या अत्र पाणि शब्दः तत्र हनन विषये करणत्वेन उपयुक्तः तस्मिन् उपपदे सति अत्र हन धातोः णवुल प्रत्यय कुत्वे हनस्वच्छिण् इत्यनेन हन घटकस्य नकारस्य तकारे अद उदायति वृद्धौ सत्याम् उपपद समासे सति पाणिघातम् इति रूपं जायते। पाणिघातं वेदिं हन्ति पादघातं भूमिं हन्ति इति रूपद्वयस्य सिद्धिः अत्र एव रूपेण अत्र जायते। हिंसार्थानां च समानकर्मणाम् इति णमूलं वक्ष्यति अहिंसार्थः अयम् आरम्भः। अग्रे तत्र अहिंसार्थानां च समानकर्मणाम् इत्यनेन णमूल प्रत्ययस्य विधानम् अग्रे तत्र भवति। अतः एतत् सूत्रमपि यत् आरब्धं वर्तते तत्र अहिंसार्थम्। अतएव अत्र अयं योगः अहिंसार्थः आरम्भः। अहिंसार्थोऽयम् आरम्भः। नित्यसमासार्थो वा अथवा नित्यसमासार्थः यथा विध्यनुप्रयोगार्थश्च यथा विधि अनुप्रयोगार्थश्च एतत् तत्र सूत्रं वर्तते। एवं अत्र काशिकाकारेण व्याख्यातम्। अग्रे काशिकाकारः कथयति पूर्वविप्रतिषेधेन हन्ते हिंसार्थस्यापि प्रत्ययः अनेन एव इष्यते असिघातं हन्ति शरघातं हन्ति। पूर्वविप्रतिषेधेन हिंसार्थक हन् धातोः अपि प्रत्ययः अनेन अनेनैव अर्थात अनेनैव सूत्रेण इष्यते। अत्र अर्थात हणमूल प्रत्ययः असिना हन्ति इति अशिना अशिघातं शरेण हन्ति इति शरघातम् एव रूपेण अत्र णमूल प्रत्ययः सिद्धः भवति। पूर्वविच्छेदेन हन्ते हिंसार्थस्यापि णमूल प्रत्ययः अनेनैव अनेनैव अर्थात अनेनैव सूत्रेण भवति। इत्थम् एतत् सूत्रस्य व्याख्यानं तत्र भगवता काशिकाकारेण विहितम् अस्ति। पश्यामस्तावत् भाष्यग्रन्थे कीदृशः विचारः एतस्मिन् सूत्रे वर्तते। भाष्यकारः कथयति हनः करणे अनर्थकं वचनं हिंसार्थेभ्यः णमूल विधानात्। अर्थात हनः करणे अनर्थकं करणे हनः इति वचनम् अनर्थकम्। कथं हिंसार्थेभ्यः णमूल विधानात् यतो हि पूर्वं सूत्रं यद् वर्तते इतः पूर्वं तत्सूत्रं यदस्ति तत्र अहिंसार्थ विषये तस्य स्वरूपम् आसीत्। अत्र हिंसार्थ विषये एतत् चिन्तनं वर्तते। अतः अत्र एवम् उक्तमस्ति यत् हिंसार्थस्य प्रत्ययः अनेन तत्र उक्तमासीत् शरघातं करणे हनः इति विषये तथैव चिन्तनम्। अत्र उच्यते यत् हिंसार्थेभ्यः णमूल विधानात् हनः करणे अनर्थकं वचनं हिंसार्थेभ्यः णमूल विधानात्। यदा हिंसार्थे णमूल विधानं सदा एव करणे भवति। अतः अत्र पृथक्तया एतस्य कथनस्य आवश्यकता नास्ति। हनः करणे अनर्थकं वचनं किं कारणं हिंसार्थेभ्यः णमूल विधानात् हिंसार्थेभ्यः णमूल विधि तेनैव अत्रापि सिद्धं भविष्यति। उच्यते अर्थवत्व हिंसार्थस्य विधानात्। अर्थवत्तु हन्तेः णमूल वचनम् अर्थात अर्थवतः एव अनेन सूत्रेण णमूल विधानं भवति। प्रश्नः भवति कः अर्थः? अहिंसार्थस्य विधानात् अहिंसार्थस्य विधानं भवति। अहिंसार्थः अहिंसार्थात् णमूल यथा स्यात् अहिंसार्थात् णमूल यथा स्यात् हिंसार्थे न भवेत्। एतदर्थम् एतत् सूत्रमस्ति। अहिंसार्थाभ्य तत्र हिंसार्थेभ्यः णमूल तत्र हिंसार्थेभ्यः णमूल विधान हिंसार्थभ्यः णमूल विधानं भवति। हिंसार्थेभ्यः णमूल विधीयते तेनैव सिद्धम्। अर्थवत्
तो अर्थवत्व हिंसार्थस्य विधानात् अर्थवत्तु हन्ते णमुल वचनम को अर्थ अहिंसार्थस्य विधानात् अहिंसार्थात् णमुल यथा स्यात् हिंसार्थे तु विहिता किंतु अहिंसार्थस्य अहिंसार्थात् णमुल विधानम से एतदर्थमेतं सूत्रम वर्तते अस्ति पुनः अयं क्वचित् हन्ति अहिंसार्थः यदर्थः विधि स्यात् प्रश्नः भवति एवं भूता कश्चन प्रयोगः वर्तते अहिंसार्थात् णमुल यथा स्यात् भवान् कथयति अस्ति पुनरयं कश्चित् हन्ति अहिंसार्थः यदर्थो विधि स्यात् उच्यते अस्ति इत्याह कुत्र वर्तते यथा पाण्युपघातं वेदिं हन्ति तो पाण्युपघातं वेदिं हन्ति इति यह प्रयोगः वर्तते तत्र हिंसा नास्ति हिंसानार्थ हिंसनम तत्र प्राण वियोगानुकूल व्यापारः तथा न भवति एवं तत्तादृशः अहिंसार्थकः अत्र हन् धातुः वर्तते पाणिघातं पाण्युपघातं वेदिं हन्ति इति नित्य समासार्थम च हिंसार्थादपि हन्ते अनेन विधि एषितव्यः नित्य समासार्थं च नित्य समासः यत्र भवति तत्र हिंसार्थक हन् धातोः अपि अनेन तत्र णमुल प्रत्ययः करणीयः वर्तते इति व्याख्याते पुनः प्रश्नः भवति कथं पुनः इच्छतापि हिंसार्थात् हन्ते अनेन विधिर् लभ्यः अर्थात पुनः हिंसार्थात् हन्ते अनेन विधि इच्छतापि कथं पुनः लभ्यः उच्यते अनेन अस्तु तेन वेत्ति तेन वा इति अत्र अनेन अस्तु तेन वा इति तेन स्यात् विप्रतिषेधेन अनेन अस्तु तेन वा इति तेन स्यात् विधि विप्रतिषेधेन अर्थात् विप्रतिषेधेन तत्र तेन कार्यं भवति हन्तेः पूर्वनिषेधः वार्तिकेनैव ज्ञापितः हन्तेः पूर्वनिषेधः कथं ज्ञायते अनेन वार्तिकेनैव ज्ञायते एवं एतस्य व्याख्यानं विहितं भाष्यकारेण अग्रे तावद् वर्तते हन्ते पूर्वनिषेधो वार्तिकेन एव ज्ञापितः यदर्थं नित्य समासार्थं च स्यात् तज्ज्ञाप्यति आचार्यः हिंसार्थादपि हन्तेः अनेन विधिर्भवति अर्थात् यथा हिंसार्थकात् हन धातोः अत्र णमुल प्रत्ययः भवति करणे हनः इति सूत्रेण तथैव अहिंसार्थादपि हन धातोः अनेन विधिर्भवति अर्थात् अत्र णमुल प्रत्ययः भवति इत्यर्थः एवं रूपेण एतस्य सूत्रस्य व्याख्यानम् अत्र भगवता भाष्यकारेण विहितम् अग्रे सूत्रं वर्तते अधिकरणे बन्धः अधिकरणे बन्धः इति सूत्रस्य किं तात्पर्यम् इति विषये आचार्यः काशिकाकारः कथयति अधिकरणवाचिनि उपपदे बधनातेः धातोः णमुल प्रत्ययो होते अर्थात बध बंधने धातोः णमुल प्रत्ययो भवति चक्रबंधम बध्नाति चक्रेण चक्रबंधम तो चक्रे बध्नाति चक्रबंधम बध्नाति कुटे बध्नाति कुटबंधम बध्नाति मुष्टौ बध्नाति इति मुष्टिबंधम बध्नाति चोरके बध्नाति इति चोरक बंधम बध्नाति अत्र अधिकरणे वाचिनि उपपदे अत्र चोरे इति मुष्टौ इति कूटे इति चक्रे इति एतेषु पूर्वपदे षत्सु अत्र अनेन सूत्रेण अत्र बन्धधातोः सर्वत्र णमुल प्रत्ययः भवति तेन एतानि रूपाणि भवन्ति अत्र यथा चक्रबन्धं बध्नाति इति चोरके बध्नाति इत्यर्थः इति रूपम् अत्र सिद्ध्यति इत्थं व्याख्यानं काशिका ग्रन्थे आयाति अत्रैव भाष्यकारस्य कः विचारः तावत् वयं विचारयामः करणे अधिकरणे बन्धः इत्यत्र भाष्यकारः प्रश्नं विदधाति इह कस्मान्न भवति ग्रामे बन्धः इति ग्रामे बन्धः
एवं रूपेण अत्र प्रयोगः कथं न भवति इति प्रश्नः। यथा अद्य ग्रामे इत्यादिकरणं वर्तते, अत्र बन्धधातुः अस्त्येव, अत्रापि णमुल् स्यात्, ग्रामे बन्धम् इति रूपं स्यात्, ग्रामे बन्धः इति कथम्? अत्र एवं प्रश्नः भवति। एतस्य प्रश्नस्य विषये अत्र भाष्यकारः कथयति यत् एवं वक्ष्यामि अधिकरणे बन्धः संज्ञायाम्, अधिकरणे उपपदे बन्धधातोः अत्र णमुल् भवति कदा? संज्ञाविषयवति। ततः कर्तृर्जीव पुरुषयोर्न शिवहो रीति। ततः अत्र कर्तृर्जीव पुरुषयोः, यत्र कर्तृत्वेन जीवः स्यात्, पुरुषः स्यात्, न शिवहो, न शधातोः वह धातुः इति प्रयोगः स्यात्, तत्र णमुल् भवति, सर्वत्र न भवति। कथं तर्हि कथं अट्टालिकाबन्धं बद्धः, चण्डालिकाबन्धं बद्धः इति रूपं कथं स्यात्? प्रश्नः भवति। तस्मिन् विषये भाष्यकारः समाधायते, उपमाने कर्मणि च इत्येवं भविष्यति। उपमाने कर्मणि च इति सूत्रेण तत्र कार्यं स्यात्। एतस्य सूत्रस्य तत्र कार्यविधाय आवश्यकता नास्ति। एवं रूपेण एतस्य सूत्रस्य व्याख्यानं भगवता भाष्यकारेण अत्र विहितमस्ति। यतो हि ग्रामे बन्धः इत्यत्र णमुल् प्रत्ययः चेत् स्यात्, ग्राम बन्धं बद्धः इति स्यात्। एतदेव तत्र कथा वर्तते। अग्रे तावत् सूत्रम् अस्ति। न अत्रैव किञ्चित् अपरमपि व्याख्यानं वर्तते। उपमाने कर्मणि च इत्येवं भविष्यति। उपमाने कर्मणि इति सूत्रेण अत्र णमुल् प्रत्ययः वर्तते इत्यर्थः। तिर्यच्यपवर्गे इति सूत्रम्, तिर्यच्यपवर्गे इति सूत्रमस्ति। एतत्सूत्रस्य व्याख्यानविषये अत्र काशिकाकारः कथयति, तिर्यक् शब्दे उपपदे क्रियधातोः क्त्वा प्रत्ययः णमुल् प्रत्ययः तो उभौ अपि प्रत्ययौ भवतः अपवर्गे गम्यमाने। अपवर्गः नाम मोक्ष फल प्राप्तिः, अपवर्गः फल प्राप्तिः, तो फल प्राप्तौ गम्यमानायाम् अत्र स्यात्। यद्यपि अत्र अवर्ग शब्दस्य भिन्नः अर्थः तिर्यच्यपवर्ग इति वर्तते। अत्र काशिकाकारः कथयति अपवर्गः नाम समाप्तिः, समाप्तिः तस्यापि तथैव तात्पर्यः सम्यक् आप्तिः अर्थात् फल प्राप्ति, सम्यक् फल प्राप्ति इत्यर्थः। अतः अत्र तादृशः अर्थः अपि धर्तुं शक्यते, समाप्य गतः इत्यर्थः। अपवर्ग इति किं? तिर्यक् कृत्वा काष्ठं गतः। अत्र फलप्राप्ति रूपः तादृशः नास्ति। अत्र तिर्यक् कृत्वा इत्येव तस्य अर्थं भवेत्। नाम अग्रे तावत् अत्र कथं वर्तते, अपवर्ग इति किं? तिर्यक् कृत्वा काष्ठं गतः। तिर्यक् कृत्वा काष्ठं गतः, अत्र तु यद्यपि प्रभावः तथा नास्ति, किन्तु तेन रूपेण तथा स्वीकर्तुं शक्यते इति प्रश्नः जागर्ति। अतएव तस्मिन् विषये भाष्यकारः अत्र कथयति, काशिकाकारः, यत् तिर्यक् शब्दे उपपदे क्रियाः क्त्वा णमुलौ प्रत्ययो भवतः अपवर्गे गम्यमाने अपवर्गः समाप्तिः तिर्यक्कृत्य गतः। एवं रूपेण अत्र समासोऽपि दृष्टः। एवं तिर्यक् कृत्वा गतः, तिर्यक्कारं गतः, सामान्य इति गतः, उभय विध अत्र तस्य ट्रेनिंग वयम्। तो एवं एतस्य विषये विचारः प्रवर्तते। अग्रे तावत् अत्र पुनः ग्रन्थकारः विचार्य तिर्यचि इति शब्दानुशासनम्। अत्र यत् सूत्रं भवति तत्र तिर्यीचि इति रूपं वर्तते, सप्तम्यन्तम् इति रूपं भवितुमर्हति। न च प्रकृतिवद् अनुकरणम्। तो एवं रूपेण
कार्यं करणीयं भवति। तेन किमायातम् अनेन व्याख्यानेन अत्र तिर्यक्शब्दे उपपदे क्रिय धातोः अपि अणोर् प्रत्ययः और अथ च एते प्रत्ययाः तस्मिन् तस्मिन् अर्थे भवन्ति। अत्र तिर्यकृत्यगतः तिर्यकृत्वागतः तिर्यक्कारं गतः एवं भूतः प्रयोग अत्र वर्तन्ते। अथ च अग्रे तत्र तावत् एतस्मिन् विषये कीदृशः विचारः काश्यग्रन्थे वर्तते उच्यते अपवर्ग इति किं तिर्यक्कृत्वा काष्ठं गतः। एवं एतस्य विषये विचारः प्रवर्तितः अवर्ग इति किं तिर्यक्कृत्वा काष्ठं गतः। तस्मिन् विषये अत्र किमस्ति एवं अग्रे तत्र विचारः भवति अपवर्ग इति किं तिर्यक्कृत्वा काष्ठं गतः। अत्र अवर्गः फलप्राप्तिरूपः अपवर्गः नास्ति इति कृत्वा अत्र न भवति। तिर्यचि इति शब्दानुशासनम् तिर्य इति शब्दानुशासन विषयः प्रयोगः समागतः। न च प्रकृति अनुकरणेन भवितव्यम् अर्थात अत्र तेन रूपेण तथा अनुकरणं न करणीयम्। अनुक्रियमाण रूप विभाजनवत् अत्र अनुक्रियमाण प्रसंगवत् अथ च आधुनिक क्रियमाण रूप विनाश प्रसंगात् एवं रूपेण अत्र न च प्रकृतिवत् अनुकरणे भवितव्यम् अनुक्रियमाण प्रकृति रूप विनाश प्रसंगात् एतदः अश अदसोमात् इति अनेन कार्यं सिद्ध्यति। पृथक्तया तद्विधानस्तस्य आवश्यकता नास्ति। एवं रूपेण कश्चन विचारः काशिककारेण प्रकटितः। पश्यामस्तावत् तिर्यच्यपवर्गे इति सूत्रविषये किं विवेचनम् अस्ति अत्र भाष्यकारस्य विचारयामस्तावत्। अत्र भाष्यकार एतस्य सूत्रविषये विचारयन् कथयति यत् अयुक्तोऽयं निर्देशः अयं यः निर्देशः सः अयुक्तः तर्कसङ्गतः नास्ति। कथं नाधा प्रत्यय इत्युच्यमाने यहैव स्यात् द्विधा कृत्य अन्य च न स्यात्। एवं तत्र विचारः भवति। एवं अग्रे तत्र विचारः भवति अयुक्तः अयं निर्देशः। एवं अत्र उच्यते भाष्यकारः अत्र अधिकं व्याख्यानं नैव विदधाति। सः कथयति अयुक्तोऽयं निर्देशः तिरश्चीति इति वक्तव्यम्। तिर्यच्च वर्गे इति न करणीयम् तिरश्ची इति कथनीयं केवलम्। अयुक्तोऽयं निर्देशः तिरश्चीति भवितव्यम्। सौत्रः निर्देशः अयं यः निर्देशः वर्तते यद्यपि तत् सौत्रः निर्देशः वर्तते तिरश्ची इति तिर्यचि इति न भवितव्यम् तिरश्चि इति भवितव्यम्। एवम् अत्र व्याख्याति। कैयटः एतस्य सौत्रः निर्देशः इति विषये लिखति अनुक्रियमाण रूप विनाश प्रसंगस्तु न परिहारः न हि प्रयोजनानुवर्ति प्रमाणम् इति तत्र लिखितमस्ति। एवं एतत् सूत्रस्य विषये व्याख्यानं सञ्जातम्। अग्रे सूत्रमस्ति नाधार्थ प्रत्यये चिवर्थे इति सूत्रम्।
इति सूत्रस्य व्याख्यान विषये वैय्यटः कथयति, काशिकाकारः कथयति, नार्थोधार्थश्च प्रत्ययो यस्मात् स एवं उच्यते। अर्थात नकारार्थे धकारार्धाकार ध इत्यस्य अर्थे ये प्रत्ययाः विहिता भवन्ति, स एवं उच्यते, स इत्थं कथ्यते। नाधार्थ प्रत्यय शब्दे च्वर्थे उपदे कृभ्यः धातुभ्यः कृभ्वो धातवो, अर्थात क्री धातो एवं तद् भू धातो कृभ्वो धातो णमुलौ प्रत्यय भवतः, क्त्वा प्रत्ययः णमुल प्रत्यय एतो दुवौ प्रत्यय भवतः। अतः नाना नाना कृत्वा गता इति केनात् कृत्वा गतः एवं रूपेण अत्र कल्पनीयम्। नाधार्थ प्रत्यय शब्दे चिवर्थम उच्वर्थे उपदे कृभो धातुः क्त्वाणमुलौ प्रत्ययो भवतः। अनाना नाना कृत्वा इति नाना कृत्य गतः, नाना कृत्वा गतः इति नाना कृत्वा गतः एवं रूपेण तस्य विषय परिकल्पना भवति। अत्र एवमेव विनाकारं गतः, नाना भूय गतः, नाना भूत्वा गतः इति नाना भूय गतः, इस रूप में तो एवं रीत्या एतस्य विचारः भवति। अग्रे तावत् कथ्यते अनाना नाना कृत्वा गतः इति नाना कृत्य गतः, नाना कृत्वा गतः, नाना कारं गतः, एते त्रयः प्रयोगाः भवन्ति एतस्मिन् विषये। विना कृत्य गतः, विना कृत्व गत एव, तो एवं अत्र विचारः सञ्जातः। अग्रे तावत् एतस्मिन् विषये काशिकाकारः व्याख्याति विना कृत्यगतः, विना कृत्वा गतः, विना कारं गतः, नाना भूय गतः, नाना भूत्वा गतः, नाना भावं गतः, विना भूय गतः, विना भूत्वा गतः, विना भावं गतः, द्विधा कृत्य गतः, द्विधा कारं गतः, द्विधा कृत्वा गतः, द्विधा भूय गतः, द्विधा भूत्वा गतः, द्विधा भावं गतः, द्वैधं कृत्य गतः, द्वैधं कृत्वा गतः, द्वैधा कारं गतः, द्वैध भूय गतः, द्वैधं भूय गतः, द्वैधं भूत्वा गतः, द्वैधं भावं गतः, एते एवं भूताः प्रयोगाः अत्र दर्शिताः। अत्र चर्थे णमुल प्रत्यय सति अक्त्वा प्रत्यय च कृते सति प्रत्ययग्रहणं किं हेरिक् कृत्वा पृथक् कृत्वा, अत्र प्रत्ययग्रहणम् अत्र कृतं वर्तते। चर्थ प्रत्ययः स्यात्, यद्यपि चर्थ प्रतीयते किन्तु अत्र तस्य तत्र नास्ति। चर्थ इति वाच्यं, चर्थ इति तत्र वाक्यस्य प्रथमं स्वरूपं वर्तते। अदय चर्थ नाना कृत्वा काष्ठानि गतः च्वार्थमर्थग्रहणम्, तो वो सब एवं रूपेण अत्र ते कल्पिताः। अग्रे तावत् एतस्मिन् विषये किं कथनीयम् उच्यते। अत्र प्रत्ययग्रहणं किं हेरिकृत्वा पृथक्कृति इति जातम्। च्वर्थ इति किं नाना कृत्वा काष्ठानि गतः, अत्रापि च्वर्थः नास्ति इति कृत्वा अत्र न प्रवर्तते। धात्वर्थम् अर्थग्रहणम्, न पुनरेक एव विनयभ्यां नानै, अत्र एतदर्थम् अत्र कार्यं कृतं वर्तते। इत्थम् एतत् सूत्रस्य व्याख्यानम् अत्र काशिका ग्रन्थे काशिकाकारेण विहितम्। पश्यामस्तावत् वयम् अत्र भाष्य ग्रंथे कीदृशः विचारः तस्मिन् सूत्रे वर्तते। अर्थग्रहणं किमर्थं, नाधार्थ इत्यत्र अर्थग्रहणं किमर्थं क्रियते। नाधा प्रत्यय इति यचि उच्यमाने इहैव स्यात् द्विधा कृत्य, इह न स्यात् द्वैधं कृत्य इति रूपं दर्शनं भवति। अर्थग्रहण पुनः क्रियमाणे न दोषो भवति, नाधार्थ प्रत्यय च सिद्धं भवति। एवमेव एवं अग्रे तत्र विचारः भवति। द्विधा कृत्य इह च न भव स्यात् द्वैधं कृत्य,
पुनर्ग्रहणे पुनः क्रियमाणे न दोषो भवति, न धा प्रत्यय सिद्धम भवति। इत्थम एतत्सूत्र से विषय भाष्य ग्रंथे विचारः कृतः। अथ प्रत्ययग्रहणं किमर्थम् इह माभूत् हिरच कृत्वा पृथक् कृत्वा तो यत्र प्रत्यय नास्ति अतः अत्र न प्रवर्तते। अग्रे सूत्रमस्ति अन्वाच्यानुलोम्ये अयुक्तोऽयं निर्देशः, अयं यः निर्देशः वर्तते तस्मिन् विषये पुनः अपि चिन्तनमस्ति। यतो हि अन्वाच्यानुलोम्ये इति सूत्र विषये व्याख्यानं कुर्वन् काशिकाकारः कथयति अन्वक् शब्दे उपपदे भूधातोः आनुलोम्यक्त्वार्णमूलौ प्रत्ययो भवतः आनुलोम्यम आनुलोमता अनुकूलत्वं परिचित्तानुविधानम अन्वक् भूयास्ते एव रूपेण तत्र किमायातम् यत् अत्र त्वा प्रत्यय कृते सति आनुलोम्यमिति भवति, यस्य अर्थः भवतु आनुलोमता अनुकूलत्वं वा इति तस्य स्वरूपं सिद्ध्यति। अग्रे तावत् विचारयामः। भाष्यग्रन्थे अयुक्तोऽयं निर्देशः अनुचीति वक्तव्यं सौत्र निर्देशः एवं रूपेण एव केवलं व्याख्यानं वर्तते, अधिकम् एतस्य सूत्रस्य व्याख्यानं नास्ति। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।